ओम मुनित्रयं नमस्कृत्य सूक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र तद्धितेषु प्राग्द्वितीयप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र चतुर्थः पाठः गतपाठः प्रवृत्तः। तस्मिन् पाठे सर्वादौ अस्माभिः सूत्रं पठितं क्रीतवत्परिमाणात् इति। तत्र प्राग्वहतेष्ठगित्यारभ्य क्रीतार्थे ये प्रत्ययाः येनोपाधिना परिमाणाद् विहिताः ते तथैव विकारे अतिदिश्यन्ते इति तस्य अर्थः दृष्टः। अणादिनाञ्चायमपवादः भवति इत्यपि दृष्टम्। तत्र निष्केन क्रीतं नैष्किकं शतस्य इत्यस्मिन् अर्थे निष्कस्य विकारः यथा तत्र क्रीतार्थे साधितं रूपं तद्वत् अत्रापि विकारार्थे अपि रूपं भवति इति। अतः निष्कस्य विकारः नैष्किकः इति अपि भवति। एवं शतस्य विकारः शत्यः शतिको वा इत्यपि भवति इति तस्य उदाहरणानि दृष्टानि। ततः परं सूत्रं पठितम् उष्ट्राद्वुञ् इति। उष्ट्रशब्दात् तत्र विकारार्थे उञ् इति प्रत्ययः भवति। तत्र औष्ट्रकः इति रूपम् अस्माभिः साधितं। प्राण्ययः अपवादः सः इत्यपि पठितं। तदनन्तरम् उमोर्णयोर्वा इति सूत्रं पठितम्। उमा इत्यस्मात् ऊर्ण इत्यस्मात् च शब्दात् तस्य विकारावयवार्थे ऊञ् इति प्रत्ययः भवति इति पठितं विकल्पेन। तत्र औमकम् औमम् और्णवम् और्णम् इति रूपं साधितं। ऊयः अभावे तु अण अथवा अण अपि च ऐ प्रत्ययः क्रमशः भवति इति अस्माभिः दृष्टं। तदनन्तरम् एण्याढञ् इति सूत्रं साधितम्। एण्याः विकारः इत्यस्मिन् अर्थे ढञ् प्रत्ययः भवति। ऐणेयम् इति रूपं भवति। एण्याः अवयवे अपि च विकारार्थे स्त्रीलिङ्गादेव अयं ढञ्, अन्यथा तु तत्र पुल्लिङ्गात् चेत् तथा तु अणैव भवति, ऐणम् इति रूपं सिद्धं भवति। तदनन्तरं गोपयसौर्यत् इति सूत्रम् अस्माभिः पठितं। गोशब्दात् पयस् इति शब्दात् च यत् इति प्रत्ययः भवति। अतः गव्यं पयस्यम् इति रूपद्वयं तत्र सिद्ध्यति। ततः द्रोश्च इति सूत्रं पठितं। द्रु इत्यस्मात् शब्दात् विकारार्थकः अवयवार्थकश्च तस्य अवयवकार्थकश्च ऊञ् इति एवं यत् इति प्रत्ययः भवति। द्रव्यम् इति रूपं सिद्धं भवति। तदनन्तरं मानेवयः इति सूत्रं पठितं। द्रु इत्यस्मात् शब्दादेव मानार्थे विकारे गम्यमाने तत्र वय इति प्रत्ययः भवति। अतः ध्रुवयम् इति रूपं तत्र अस्माभिः साधितं। ततश्च फले लुक् इति सूत्रम् अस्माभिः पठितं। विकारावयववृत्तस्य लुक् स्यात् फले इति तस्य अर्थः पठितः। आमलक्याः फलम् आमलकम् इति उदाहरणं साधितं। ततः परं प्लक्षादिभ्योण् इति सूत्रम् अस्माभिः पठितं। प्लक्षादिगणे पठिताः शब्दाः अपि अस्माभिः पारायणीकृताः। ततश्च प्लक्षादिगणपठितेभ्यः शब्देभ्यः तस्य विकारः तस्य अवयवः इत्यस्मिन् अर्थे अण इति प्रत्ययः भवति इति। अतः प्लक्षस्य विकारः अवयवो वा इत्यस्मिन् अर्थे प्लाक्षम् इत्यादीनि रूपाणि अस्माभिः तत्र दृष्टानि इति। एतावान् विषयः अस्माभिः गते पाठे पठितः। अयं च अस्माकं चतुर्थः पाठः प्राग्द्वितीयप्रकरणस्य सम्पन्नः। अधुना तावत् प्राग्द्वितीयप्रकरणस्य तत्र अग्रे पञ्चमः पाठः आरब्धः भवति। गतपाठस्य अन्ते व्याख्यातुः पङ्क्तिः इत्थम् आसीत्।
नन्वस्य फले अणो लुक् कुतो न इत्यतः विधानेति इति। इतः अग्रे अस्माभिः इदानीम् अग्रिमं सूत्रं पठनीयं भवति। अग्रिमं च सूत्रं भवति एवं न्यग्रोधस्य च केवलस्य इति अस्ति सूत्रम् अग्रिमम्। अधुना सप्तमाध्यायं प्रविष्टः ग्रन्थकारः, तृतीयः पादः अस्ति, पञ्चमं च इदं सूत्रं वर्तते। तत्र अस्माभिः प्लक्षादिगणे न्यग्रोधशब्दः खलु पठितः। प्लक्ष इति शब्दसमनन्तरमेव न्यग्रोधशब्दः अस्ति। गतपाठे मया इत्थमुक्तमासीत्, तत्र ऐजागमविधिः अस्माभिः पठितः न पठितः, परन्तु अधुना इदानीं पठ्यमानः वर्तते। तद् मम अन्यथा स्मरणम् आगतं, तत् पठिष्यमाणः विधिः वस्तुतः अधुना। अतः प्लक्षादिगणे न्यग्रोधशब्दः यः पठितः वर्तते तद्विषये विशेषेण व्यवस्थापकम् इदं सूत्रं भवति। आदिवृद्धेः निषेधविधायकम् ऐजागमविधायकं च। तत्र न्यग्रोधस्य इति षष्ठीविभक्तेः एकवचनं भवति, च इति अव्ययपदं भवति, केवलस्य इति च षष्ठीविभक्तेः एकवचनान्तं रूपं भवति। तत्र कथयति व्याख्यातारं पश्यन्तु। नैवाभ्याम् इति उत्तरसूत्रमिदं नैवाभ्यां पदान्ताभ्यां पूर्वौ तदाभ्यामैच् इति सूत्रमस्माभिः पूर्वं पठितम् अस्ति अपत्याधिकारप्रकरणे वैयासकिः इत्यादिरूपसाधनवेलायां। तत्समनन्तरमेव इदं सूत्रं भवति। तत्र न्यग्रोधस्य च केवलस्य इति। तर्हि नैवाभ्यां पदान्ताभ्यां पूर्वौ तदाभ्यामैच् इत्यस्मात् सूत्रात् प्रकृते नैवाभ्यां पूर्वौ तदाभ्यामैच् इति इमानि सर्वाणि अपि पदानि लभ्यन्ते अनुवृत्य। पदान्ताभ्याम् इति न लभ्यते, अथवा लभ्यते वा न वा इति ज्ञास्यते अग्रे व्याख्यानद्वारा समग्रं पठित्वा। ततः तद्धितेष्वचामादेः इति सूत्रम्, अचोण्यणिति इति सूत्रं, मृजेर्वृद्धि इत्यस्मात् वृद्धिः अङ्गस्य, इमानि सूत्राणि अत्र अनुवर्तन्ते। कथयति व्याख्याता अग्रे अस्येति। मूले पश्यन्तु, अस्य न वृद्धिः ऐजागमश्च इति। कथयति अस्य इति नाम अग्रे कथयति केवलस्य न्यग्रोधस्य इत्यर्थः। नाम न्यग्रोधशब्दविषये इति उच्यते। अग्रे उच्यते केवलत्वं पदान्तरविहीनत्वं, नाम अन्यस्य पदस्य प्रकृते ग्रहणं नास्ति, केवलस्य न्यग्रोधशब्दस्य एव ग्रहणं वर्तते। अग्रे कथयति अपि च वयं जानीमः, अस्माभिः पूर्वमपि प्रतिपादितं वर्तते, यत् आदिवृद्धिं प्रबाध्य ऐजागमप्रवृत्तिः भवति। अतः एतादृशः अर्थः लब्धः कः? अस्य न वृद्धिः ऐजागमश्च इति। अपि च नैवाभ्याम् इत्यतः सः न आगत एव खलु। अस्तु, अग्रे उच्यते न्यग्रोहति इति न्यग्रोधः, नाम न्यग्रोधशब्दस्य व्युत्पत्तिं वदन्तः सन्ति। न्यग्रोधो नाम वटवृक्षः इत्यर्थः। अतः न्यग् रोहति, यस्य रोहणं न्यक् अर्थात् ऊर्ध्वभागात् अधोभागं प्रति भवति। न्यक् इति अव्ययम् अपि भवति। रोहति, वयं पश्यामः, महावटवृक्षः खलु भवति, सः एकवारम् उपरि गच्छति, पुनः अधः आगच्छति तस्य मूलानि।
शाखाः तस्य भूमिं प्रविशन्ति, पुनः भूमौ पुनः विलीनाः भवन्ति शाखाः, भूम्या युक्ताः भवन्ति न्यग्रोधशाखाः, वटशाखाः। अतः न्यग्रोहति इति न्यग्रोध इति व्युत्पत्तिपक्षे, नाम एतादृशव्युत्पत्त्याश्रयणपक्षे यद्यपि नैवाभ्याम् इत्येव सिद्धं, नैवाभ्यां पदान्ताभ्याम् इत्यनेन एव अत्र ऐजागमः सिद्धः। कुतः? यकारस्य पदान्तत्वात्। न्यक् नि अक्, न्यग् नि अग्, तद् नि इत्यत्र यः इकारः तस्य यण यकारः लभ्यते, स च पदान्तस्थः। गतिसमासादिकमपि यदि कुर्मः अत्र तर्हि कथयति तथापि केवलस्य एव इति नियमार्थं सूत्रम्। नाम अव्युत्पत्तिपक्षः यः स्वीक्रियते, अव्युत्पत्तिपक्षे केवलन्यग्रोधशब्दे तत्र यकारात् पूर्वम् ऐजागमः स्यात् इति एतदर्थमिदं सूत्रम् इत्यर्थः। तदेव अग्रे कथयति, अव्युत्पत्तिपक्षे तु यकारस्य अपदान्तत्वात् विध्यर्थमेव इति। नाम अव्युत्पत्तिपक्षम् आश्रयेम यदि अत्र, तर्हि तु न्यग्रोधशब्दे यः यकारः तस्य पदान्तत्वं न भवति, अपदान्तत्वमेव भवति। अतः तादृशापदान्तत्वसमये तु इदं सूत्रम्, अथवा तादृश अपदान्तत्वपक्षे तु इदं सूत्रं विध्यर्थमेव भवति। नाम तदा नैवाभ्यां पदान्ताभ्याम् इत्यनेन यकारस्य पदान्तत्वाभावात् ऐजागमः वक्तुं न शक्यः अव्युत्पत्तिपक्षे। व्युत्पत्तिपक्षे तु वक्तुं शक्यः। व्युत्पत्तिपक्षे तु न्यग्रोधशब्दः अव्युत्पन्नः, तत्र यकारः न पदान्तस्थः। अतः नैवाभ्याम् इत्यनेन अप्राप्ते एतेन सूत्रेण न्यग्रोधस्य च केवलस्य इत्यनेन तत्र ऐजागमः वृद्धिं प्रबाध्य वक्तव्यः इति कृत्वा अयं सूत्रारम्भः क्रियते इत्यर्थः। तदेव इत्थं सूत्रार्थम् उक्त्वा मूले अपि उदाहरणं कथयति, नञ्यग्रोधम् इति। तत्र न्यग्रोधस्य अवयवः विकारो वा इति विग्रहः भवति। प्लक्षादिभ्यो पूर्वं यत् सूत्रं पठितं, यतः प्लक्षादिगणे न्यग्रोधशब्दो भवति, तेन सूत्रेण अण भवति। न्यग्रोध अण ऐज वृद्धिः प्राप्ता भवति तद्धितेषु चामादेः इत्यनेन, ततः वृद्धिं प्रबाध्य प्रकृते ऐजागम एव भवति। वृद्धेः बाधः अत्र कुतः अपेक्षितः इति अस्माभिः नैवाभ्याम् इत्यादि सूत्रपठनवेलायां विस्तरेण ज्ञातं वर्तते, ससिद्धान्तम्। एवं किल? ततः न्यग्रोधस्य च केवलस्य इत्यनेन सूत्रेण वृद्धिं प्रबाध्य ऐजागमे सति न ऐयग्रोध भत्वात् अलोपः नञ्यग्रोधः इति रूपं सिद्धं भवति, इति शब्दः सिद्धः भवति। ततः सुप्रत्ययः तस्य स्थाने अं पूर्वरूपादिकं विधाय नञ्यग्रोधम् इति रूपं लभ्यते। एवं खलु? केवलस्य न्यग्रोधशब्दविषये एषा व्यवस्था उच्यते इत्यपि स्मर्तव्यम्। अतः प्रत्युदाहरणं प्रस्तौति व्याख्यातारं पश्यन्तु। केवलस्य किं न्याग्रोधमूलाशालयः इति। नाम केवलः न्यग्रोधः यदि न भवति, परन्तु अत्र न्यग्रोधमूल इति शब्दः वर्तते, तस्मात् तु अणि सति वृद्धिरेव भविष्यति, ऐजागमः न भविष्यति। कुतः? यतः तत्र केवलः न्यग्रोधशब्दः नास्ति, अपि तु न्यग्रोधमूलशब्दः वर्तते। अतः अत्र तु वृद्धिः भविष्यत्येव। यकारोत्तरवर्ती यः अकारः तस्य स्थाने आकारः भवत्येव। अतः न्याग्रोधमूलाः शालयः नाम धान्यविशेषः इति तत्र अर्थः
इति तत्र केवलस्य इति पदस्य प्रयोजनं सूत्रे अवगन्तव्यम्। समीचीनम्। इत्यस्ति कश्चन विशेषः अस्मिन् सूत्रे। तर्हि वयम् इदानीम् अग्रिमं सूत्रं पठामः। अग्रिमं सूत्रं वर्तते, पुनः चतुर्थाध्यायं प्रति आगच्छति ग्रन्थकारः। सूत्रमस्ति न्यग्रोधस्य च क्षन्तव्यः जम्ब्वा इति। जम्ब्वाः इति एकं पदं वर्तते। शाकल्यलोपद्वारा विसर्गदर्शनं न जायमानम् अस्ति। जम्ब्वाः षष्ठ्यन्तम् इत्युक्तमेव। वा इति अव्ययपदं वर्तते। तत्र प्रक्षादिभ्योऽण् इत्यस्मात् सूत्रात् अण् इत्यनुवर्तते। फले लुक् इत्यस्मात् सूत्रात् फले इत्यनुवर्तते। तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा। एतानि च सूत्राणि अत्र अनुवर्तन्ते। तत्र सूत्रार्थः द्रष्टव्यः। मूले कथयति पश्यन्तु। व्याख्याता इङ्गितं करोति जम्विति। मूले पश्यन्तु। जम्बूशब्दात् फले अण्वा स्यात् इति। तत्र तस्य विकारः कीदृशः अत्र अपेक्षितः? जम्ब्वाः फलरूपः। जम्बू इत्यत्र ऊकारान्तस्त्रीलिङ्गशब्दः भवति। तस्य षष्ठी अस्ति इत्युक्तमेव। कथयति व्याख्याता जम्ब्वाः फलमित्यर्थः इति। तर्हि तत्र कथयति सूत्रार्थं पुनः पश्यन्तु। जम्बूशब्दात् फले अण्वा स्यात्। जम्बू इत्यस्मात् शब्दात् फलरूपे विकारे गम्यमाने अणप्रत्ययः विकल्पेन भवति इति। अतः जाम्बवम् इति रूपं साध्यते। तर्हि जम्बू अण आदिवृद्धि ओर्गुणः अवादेशः आदिवृद्धिः। जाम्बव जाम्बव सु अम्पुरुरूपं जाम्बवम् इत्यर्थः। फलविशेषः भवति। कथयति मूले पश्यन्तु। पक्षे ओरङ् तस्य लुकु जम्बू खलु। नाम पक्षे विकल्पेन खलु अयं तत्र अण् प्रत्ययः। अतः पक्षे ओरङ् इति नाम उकारान्तः खलु अयं शब्दः। अतः पक्षे ओरङ् इति नाम अयं भवति। तत्र व्याख्याता कथयन् अस्ति पश्यन्तु। अयो लुकि नाम अयः लुक् भवति विशेष्यानुसारेण। विशेष्यं किं? विशेष्यं तु फलं खलु। अतः विशेष्यानुसारेण नपुंसकत्वात् ह्रस्वेति भावः। विशेष्यं नपुंसकलिङ्गे वर्तते। अतः यल्लिङ्गं यदवचनं याजविभक्तिविशेष्यस्य इत्यादि न्यायं पुरस्कृत्य तत्र फलरूपविकारार्थे यः प्रत्ययः विहितः प्रकृते ऐ ओरञ् इत्यनेन तस्य तु लुक् कृतः। परन्तु सत्यं यल्लिङ्गं यदवचनम् इत्यनेन जम्बू इत्यस्यापि नपुंसकलिङ्गत्वं भवति। अतः ह्रस्वनपुंसके प्रातिपदिकस्य इत्यनेन जम्बू इति ऊकारान्तस्य अस्य प्रातिपदिकस्य ह्रस्वादेशः भवति। अतः जम्बु इति भवति। एवं खलु। ततः सुप्रत्ययः आगच्छति, तस्य लोपः भवति। यथा मधु इति शब्दात् भवति तद्वत्। अतः जम्ब्वाः फलं जम्बु इत्यपि भवति, जाम्बवम् इत्यपि भवति इति। समीचीनम्। इदानीं विशेषः कश्चन अग्रे
अत्र अस्ति उच्यमानः जम्बूशब्दविषये एव सूत्रं वर्तते। लुप्च इति सूत्रे द्वे पदे स्तः। लुपु इत्येकं, च इति चापरम्। लुप् इति प्रथमान्तम् अस्ति, वयं जानीमः। च इति अव्ययपदं वर्तते इत्यपि वयं जानीमः। तत्र प्रकृतसूत्रं प्रति जम्ब्वा इत्यस्मात् सूत्रात् जम्ब्वाः इत्यनुवर्तते षष्ठ्यन्तं। फले लुक् इत्यस्मात् फले इत्यनुवर्तते सप्तम्यन्तं। तस्य विकारः इत्यस्य अनुवर्तनं भवति, तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति इमानि च सूत्राणि अत्र अनुवर्तन्ते। तत्र लुप् च इत्यस्य अर्थं कथयति। मूलं पश्यन्तु। जम्ब्वाः फलप्रत्ययस्य लुब् वा स्यात् इति अवधानं कर्तव्यम्। पूर्वम् अस्माभिः जम्बु जाम्बवम् इति रूपद्वयं साधितं वर्तते, स्मर्तव्यम्। तत्रापि जम्बु इति शब्दः यः, तस्मात् फले लुक् इत्यनेन अस्माभिः विहितस्य अयः लुक् विहितः। कः विहितः? लुक्। इदानीं तस्मादेव जम्बु इति शब्दात् षष्ठ्यन्तात् फलप्रत्ययस्य लुप् उच्यमानः वर्तते इति स्मर्तव्यम्। लुकि लुपि च भेदः अस्ति अपि नास्ति अपि। भेदः कः? अभेदः कः? यत् उभाभ्याम् अदर्शनमेव क्रियते, अर्थात् लोप एव क्रियते। लोपस्य एव इमाः आख्याः वर्तन्ते, लुक्ष्लुलुपः। परन्तु फले लुक् इत्यनेन सूत्रेण तु लुक् विधीयते, समीचीनं। नाम अदर्शनमेव सोऽपि, तदपि एकं। प्रकृतसूत्रेण तु लुप् विधीयते, नाम अदर्शनमेव, तदपि नास्ति भेदः। परन्तु लुग्विधानमाश्रित्य यानि कार्याणि, लुप् इति विधानमाश्रित्य च यानि कार्याणि, तेषु कार्येषु नाम इतराणि यानि कार्याणि एतेषां कारणात् सम्प्राप्तानि भवन्ति, तेषु कार्येषु भवति कश्चन भेदः। तद् वयं पठिष्यामः अग्रे। तदेव कथयन् अस्ति व्याख्यातारं पश्यन्तु। सूत्रार्थस्तु ज्ञात एव। कथयति लुकैव सिद्धे लुब्विधेः फलमाह इति। भोः, अदर्शनमेव खलु कर्तव्यं? तत्तु फले लुक् इत्यनेन लुकापि लभ्यते खलु। तर्हि लुब्विधिः कुतः? लुब्विधेः प्रयोजनं किं? तस्य फलं किम्? इच्छित् मूले तद् मूलं प्रति इङ्गितं करोति। लुपि युक्तवद्व्यक्तिवचने एवं खलु। तत्र मूलं पश्यन्तु। लुपि युक्तवद् जम्ब्वाः फलं जम्बूः। पश्यन्तु, लुपि युक्तवद् व्यक्तिवचने अस्माभिः पठितमस्ति। लुपि सति युक्तवत् नाम प्रकृतेः यल्लिङ्गं यच्च वचनं भवति, तदेव लिङ्गं तच्च वचनं
निष्पन्नस्य रूपस्य विशेषणभूतस्यापि भवति इति अस्माभिः पूर्वं विस्तरेण पठितमस्ति जनपदे लुप् इत्यतः आरभ्य तदशिष्यं संज्ञा प्रमाणत्वात् इत्यादि सर्वं विस्तरेण पठितमासीत् भवन्तः स्मरेयुः। तर्हि पश्यन्तु जम्ब्वाः फलम् इत्यर्थः भवति। प्रयोगः कः? जम्बूः। कथयति अग्रे फलप्रत्ययस्य लुपियुक्तवत्वेन विशेष्यलिङ्गवचने बाधित्वा नाम विशेष्यस्य लिङ्गं किं? विशेष्यं किं? फलं खलु, तस्य लिङ्गं किम्? नपुंसकलिङ्गम् एकवचनं च। अतः विशेष्यलिङ्गवचने बाधित्वा स्त्रीत्वम् एकवचनं चेत्यर्थः। जम्ब्वाः तत्र प्रकृतिः का? जम्बू खलु, सा कस्मिन् लिङ्गे इति चेत् स्त्रीलिङ्गे खलु। अतः तस्याः लिङ्गं तस्याञ्च विद्यमानं वचनमेव निष्पन्नस्य रूपस्यापि भविष्यति इति तदेव कथयति। तथा च जम्ब्वाः फलान्यपि जम्बूरेव इति एवं खलु। जम्ब्वाः फलानि अपि, फलानि नाम तत्र फलानि नपुंसकलिङ्गे फलानि यदि बहुवचने च सन्ति तर्हि तेषां फलानि अपि जम्बूः इत्येव भवति। कुतः? यतः प्रकृतिः या वर्तते जम्ब्वाः इत्यत्र जम्बू इति सा एकवचनस्था प्रकृतिः वर्तते। सा चेयं व्यवस्था अस्माभिः लुपियुक्तवद्व्यक्तिवचने इत्यत्र विस्तरेण पठिता वर्तते। एवं खलु। एवं तर्हि जम्ब्वाः फलानि इत्यस्मिन् अर्थे कति रूपाणि सम्पन्नानि? पश्यन्तु जम्ब्वा वा इत्यनेन अणः पक्षे जाम्बवम् इत्येकं रूपम्, अयः पक्षे फले लुक् इत्यनेन लुकि सति जम्बु इत्येकं रूपम्, तस्य अयः लुपः पक्षे एवं खलु अन्येव खलु अत्र विधेयः। तस्य लुपः पक्षे तत्र फलार्थे फलविकारार्थे यः प्रत्ययः विहितः तस्य लुपः पक्षे तु जम्बूः इत्येव रूपं भवति। कुतः? लुपियुक्तवद् लुप् जातः तर्हि लुपि सति लुपियुक्तवद्व्यक्तिवचने इत्यपि सूत्रम् अनुक्षणमेव प्रवृत्तं भवति। अतः जम्ब्वाः फलं जम्बूः। तर्हि जम्ब्वाः फलं जाम्बवम् अपि भवति, जम्बू अपि भवति, जम्बूः इत्यपि भवति इति अस्माभिः स्मर्तव्यं नितान्तम्। समीचीनम् इति अयं कश्चन विशेषः अत्र वर्तते। अत्र वार्तिकानि कानिचन अग्रे वर्तन्ते, तानि अपि पठनीयानि। परन्तु एतावान् विषयः यः पठितः तं विषयं बुद्धौ संस्थाप्यैव अग्रिमाणि वार्तिकानि इमानि यदि पठ्येरन् तर्हि इतोपि अस्माकं तत्र प्रयोजनाय इदं भवति। अस्तु, अग्रे तत्र वार्तिकमस्ति फलपाकशुषामुपसङ्ख्यानम् इत्यस्ति। वार्तिकस्य पदच्छेदः कर्तव्यः। वार्तिके फलपाकशुषाम् इत्येकं पदं वर्तते, उपसङ्ख्यानम् इति च अन्यत् पदं वर्तते। तत्र उच्यते नाम विग्रहं कथयति, फलपाकशुषाम् इत्यस्य विग्रहं कथयति। व्याख्यातारं पश्यन्तु। फलपाकेन शुष्यन्ति इति फलपाकशुषः उपपदसमासः अत्र वर्तते। तेषां फलपाकशुषां, परन्तु फलपाकशुषः के? ओषधयः,
तद् कथयन्नस्ति व्याख्याता। फलपाकशुषः ये औषधयः वर्तन्ते खलु, फलपाकेन शुष्यन्ति याः ये औषधयः। कथयति तद्वाचिभ्यः परस्य, नाम तद्वाचकाः सन्ति ये शब्दाः, तेभ्यः परस्य फलप्रत्ययस्य लुपः उपसङ्ख्यानमित्यर्थः। नाम फलप्रत्ययस्य लुपः उपसङ्ख्यानं नाम वचनं कर्तव्यम् इति वार्तिकस्य अर्थो भवति। अग्रे कथयति फले लुकु इत्यस्यापवादः, नाम फले लुक् इति यत् सूत्रं तस्य अयमपवादो भवति इत्यर्थः। एवं खलु। तत्र उदाह्रियते, उदाहरणेन फलपाकेन कथं शोषणं भवति तद् अपि स्पष्टं भविष्यति। उच्यते तत्र व्रीहयः इत्यस्ति उदाहरणं। तर्हि तत्र कथं विग्रहः इति चेत् व्रीहीणां फलानि, विशेषणं फलानि इत्येव। व्रीहीणां फलानि व्रीहयः भवन्ति, एवं खलु। तद् व्याख्याता कथयति व्रीह्याख्यानाम् औषधीनां फलानि इत्यर्थः, एवं खलु। तर्हि तत्र व्रीहीणां फलानि इति व्रीहिशब्दात् बिल्वादिभ्योण् इत्यनेन सूत्रेण अणप्रत्ययः भवति, विकारार्थकः अवयवार्थको वा। ततः फलपाकशुषामुपसङ्ख्यानम् इत्यनेन वार्तिकेन तस्य अणः लुप् भवति। ततः लुपियुक्तवद्व्यक्तिवचने सति तत्र व्रीहिशब्दस्य नाम प्रकृतिभूतस्य व्रीहिशब्दस्य यल्लिङ्गं यच्च वचनं तदेव निष्पन्नस्यापि रूपस्य भवति। कुतः लुप् जातः अस्ति, न तु लुक् जातः अस्ति इति स्मर्तव्यम्। अतः व्रीहीणां फलानि व्रीहयः भवन्ति इति स्मर्तव्यम्। सम्यक्। अग्रे उक्तं पश्यन्तु, एवं मुद्गाः इति कथयति। मुद्गानां फलानि, तानि अपि मुद्गाः इत्युच्यन्ते। तत्रापि मुद्ग इति षष्ठ्यन्तात्, बहुवचनान्तात् षष्ठ्यन्तात्, तदेव बिल्वादिभ्योण् इत्यनेन अण् भवति। तदेव व्याख्याता अग्रे कथयन्नस्ति बिल्वाद्यणो लुपु, नाम बिल्वादिगणयं शब्दः पठितः, अतः तस्य विकाराद्यर्थे फलरूपे विकारार्थे अणप्रत्ययो भवति, तस्य च लुप् भवति। अतः तत्र लुपि सति लुपियुक्तवद्व्यक्तिवचने इत्यनेन तदेव मुद्गशब्दस्य यल्लिङ्गं यच्च वचनं तदेव निष्पन्नस्य विशेषणरूपस्यापि भवति। तर्हि मुद्गस्य फलानि मुद्गाः इत्युच्यन्ते। तदेव अग्रे कथयन्नस्ति युक्तवद्भावात् पुंस्त्वं नाम उदाहरणद्वयायापि कथयन्नस्ति, नाम लुपियुक्तवद्व्यक्तिवचने इत्यनेन इत्यर्थः। अपि च अग्रे उक्तं न तु विशेष्य निघ्नत्वं, नाम फलानि विशेषरूपाणि खलु, तानि नपुंसकलिङ्गे वर्तन्ते। तद्वत् व्रीहीणि इति वा मुद्गानि इति वा इत्येवं रूपाणि न भवन्ति। व्रीहयः मुद्गाः इत्येवं रीत्यैव तत्र रूपाणि भवन्ति इत्यर्थः। एवं किल। अपि च फलपाकशुषां नाम फलपाकेन शुष्यन्ति, नाम अत्र भावः कः इति चेत् यथा व्रीह्यारोपणं क्रियते किल क्षेत्रेषु केदारेषु, अथवा मुद्गानां, ततः तेषाम् अङ्कुरणं जायते, सस्यं भवति, सस्यानन्तरं क्षेत्रे तेषां फलोत्पत्तिः भवति, नाम बीजोत्पत्तिः भवति, तेषां पाकः जायते। तादृशफलपाकानन्तरं शुष्यन्ति तानि व्रीहिसस्यरूपाणि अथवा व्रीहिरूपाणि सस्यानि अथवा
मुद्गरूपाणि मुद्गानां सस्यानि वा तानि शुष्यन्ति शोषणं नाम शुष्कतां समवाप्य बीजरूपम् अन्ततो गत्वा गृह्णन्ति। तादृशफलपाकशुषां शब्दानाम् अपि तत्र यः विकारार्थकः नाम एतेभ्यः शब्देभ्यः अपि यः विकारार्थकः प्रत्ययः विधीयते तस्यापि लुप् वक्तव्यः। लुपः च प्रयोजनम् अदर्शनं तु अस्ति एव, तेनैव सह तत्र लुपियुक्तवद् व्यक्तिवचने इत्यनेन सूत्रेण तत्र युक्तवद्भावोऽपि उद्देश्यं भवति इति। सम्यक्। तर्हि अयं कश्चन विशेषः अत्र भवति। इदानीम् अग्रे पुनः अत्र किञ्चन वार्तिकं विद्यते। वार्तिकं तद् अस्ति एवं, कथम् इति चेत् पुष्पमूलेषु बहुलम् इति व्याख्याता कथयन्नस्ति। इदं वार्तिकमस्ति, इदमपि वार्तिकमस्ति। तत्र पुष्पमूलेषु इति सप्तम्यन्तं पदं भवति, बहुलम् इति तु प्रथमान्तं पदं भवति। तत्र व्याख्यायाम् अर्थं कथयन्नस्ति अस्य वार्तिकस्य। किं कथयति? विकारावयवप्रत्ययस्य लुप् स्यादिति शेषः इति। कदा? पुष्पमूलार्थः यदि गम्यमानः भवतु, पुष्पार्थः मूलार्थः च यदि गम्यमानः भवतु, पुष्पाणि च मूलानि च पुष्पमूलानि तेषु पुष्पमूलेषु, तर्हि तादृशः अर्थः यदा गम्यमानः भवति तदा तत्र अस्माभिः विकारावयवप्रत्ययस्य लुप् वक्तव्यः, लुप् भवति इति सूत्रस्य अर्थः। लुप् स्यात् इति शेषः। उदाहरणं पश्यन्तु। मल्लिकायाः पुष्पं मल्लिका पुष्पार्थे, एवं खलु? तत्र व्याख्याता किमपि कथयन्नस्ति। अथ द्वितीयं प्रागीषात् इत्यनुवृत्तौ मादीनां च इति फिट् सूत्रेण मध्योदात्तो मल्लिका शब्दः, नाम मल्लिका शब्दः मध्योदात्तः वर्तते इत्यर्थः। तेन किमर्थमिदं वदन्नस्ति कथयति। ततः अनुदात्तादेश्च इति अयो लुप्। मल्लिका इति शब्दात् मल्लिकायाः अवयवः अर्थः अवयवः विकारो वा इत्यस्मिन् अर्थे तत्रापि कीदृशः अवयवः? पुष्परूपः अवयवः इत्यस्मिन् अर्थे अयं प्रत्ययः विधीयते। तस्य अनेन लुप् केन? पुष्पमूलेषु बहुलम् इति अनेन इति अयः तत्र लुप् भवति, एवं खलु? लुप् जातः यदि तर्हि तदेव लुपियुक्तवद् व्यक्तिवचने तदेव अग्रे कथयन्नस्ति युक्तवत्वात् स्त्रीत्वम् इति। तर्हि लुपियुक्तवद् व्यक्तिवचन इत्यनेन सूत्रेण तत्र यथा मल्लिका इति प्रकृतेः वचनं लिङ्गं च तद्वदेव निष्पन्नस्य रूपस्यापि। तर्हि पुष्पम् इदं पुष्पं मल्लिका पुष्पं, मल्लिकायाः पुष्पं मल्लिका इति भवति इत्यर्थः। पुष्पं नपुंसकलिङ्गे चेत् इदं नपुंसकलिङ्गे न भवति। कुतः? युक्तवद्भावेन लुपियुक्तवद् व्यक्तिवचने इति नियमेन। तच्च अस्माभिः पूर्वं विस्तरेण स्फुटीकृतं वर्तते। समीचीनम्। अग्रे पुनः उदाह्रियते। कथयति जात्याः पुष्पं जाती कश्चन वृक्षविशेषः अथवा वृक्षकविशेषः जाती इति तस्य नाम स्त्रीलिङ्गे।
तर्हि जात्याः पुष्पं जाती इत्येव भवति, न तु जातं। तत्र कथयति व्याख्याता, लघावन्ते इत्यन्तो दात्तः इत्यन्तो दात्तो जातशब्दः इति। वस्तु दीर्घ ईकारान्तः वक्तव्यः इति मे भाति। जात्याः जातीशब्दः इति वक्तव्यम् व्याख्यात्रा। अत एव जात्याः पुष्पं जाती इत्युच्यते वा न वा? तदेव मूलशब्दः अत्र जाती इति ईकारान्तः एव वर्तते। जातिः या भिन्ना वर्तते सा नात्र विवक्षिता, वृक्षकविशेषः एषः। तर्हि प्रकृते ह्रस्व अकारान्ततया तु विग्रहे, नाम जातिशब्दः इत्यत्र ह्रस्वः इकारः यः उच्यमानः अस्ति सः तु चिन्तनीयः, दीर्घः अत्र वक्तव्यः स्यात्। कथयेत् ततः अनुदात्त, नाम तदेव लघावन्ते बह्वशो उदात्तः इति सूत्रम् अस्माभिः पठितं खलु, फिट् सूत्रं। मूले अग्रे पठिष्यते, परन्तु असकृत् स्मृतं खलु। उच्यते ततः अनुदात्तादेश्च इत्यनेन इति अयः अनेन लुप्, नाम अनुदात्तत्वम् अस्य सम्भवति खलु जातिशब्दस्य, केन? लघावशान्ते बह्वशो उदात्तः बह्वशो अनुदात्तः इत्यनेन अन्तोदात्तत्वं क्रियते खलु। अन्तोदात्तत्वं क्रियते चेत् अनुदात्तादित्वं स्वयमेव आगच्छति, एवं खलु। तर्हि अनुदात्तादेश्च इत्यनेन अयः ऐ प्रत्ययः भवति, तस्य अयः अनेन लुप् भवति, केन? तत्र इदं यद् वार्तिकम् अस्माभिः पठ्यमानं वर्तते, किं नैव पुष्पमूलेषु बहुलम् इत्यनेन, अतः लुप्। अग्रे कथयति युक्तवत्वात् स्त्रीत्वम् इति। लुप्युक्तवद् व्यक्तिवचने इत्यनेन जाति इति ईकारान्तस्य शब्दस्य यल्लिङ्गं यच्च वचनं तदेव निष्पन्नस्य अधुना विशेषणरूपस्य शब्दस्यापि लिङ्गं वचनं च भवति, एवं खलु। अतः जात्याः पुष्पं जाती इति भवति इत्यर्थः। सम्यक्। ततः एतत्तु पुष्परूपविकारार्थे लुपः उदाहरणद्वयम् उक्तम्। इदानीं तत्र पुष्पमूलविषये अपि वदिष्यति वा इति द्रष्टव्यम् अग्रे। तस्मिन् विषये अग्रिमम् उदाहरणं वदन्नस्ति। कथयति विदार्याः मूलं विदारी इति। व्याख्याता कथयति जातिङीषन्तम् इदं प्रत्ययस्वरेण अन्तोदात्तम् इति। विदारी शब्दः अत्र जातेरस्त्रीविषयादयो पदात् इत्यनेन सूत्रेण ङीष् प्रत्ययः क्रियते, अतः प्रत्ययस्वरेण प्रत्ययमाश्रित्य अत्र अन्तोदात्तस्वरः प्रवर्तते। अन्तोदात्तत्वं यदि अस्ति तर्हि अनुदात्तादित्वम् अस्य भवति एव। अनुदात्तं पदमेकवर्जम् इति नियमेन तच्च विस्तरेण स्वरप्रकरणे पठिष्यते, परन्तु तत्र महती चर्चा एतेषां स्वराणां विषये अस्माभिः तत्र प्रसङ्गेषु कृतैव अस्ति, एवं खलु। तर्हि तत्र उच्यते अनुदात्तादित्वात् ऐ अर्थात् अनुदात्तादेश्च इत्यनेन ऐ प्रत्ययः विधीयते। ऐ नाम ऐ अग्रे कथयति तस्य, नाम तस्य अयः लुप् नाम लुप् भवति इत्यर्थः। ततः उच्यते युक्तवत्वात् स्त्रीत्वं, नाम लुप्युक्तवद् व्यक्तिवचने इत्यनेन सूत्रेण तस्य स्त्रीत्वं भवति, स्त्रीलिङ्गत्वं भवति। एवं खलु। अतएव बिदारी इत्येव, बिदार्याः मूलं बिदारी इत्येव उच्यते। अन्यथा तदेव, नाम युक्तवद् व्यक्तिभावः यदि न स्यात् तर्हि विदार्याः मूलम् अपि विदारम् इति भवति स्म, परन्तु
तत्तु नापेक्षितं, विदारी इत्येव रूपम् अपेक्षितम्। अतः एव लुप् एतेन वार्तिकेन उच्यते। लुपः प्रयोजनमेव इदं किं युक्तवद्भावः, युक्तवद्भावो नाम लुपि युक्तवद्व्यक्तिवचने इति इत्यर्थः। सम्यक्। अग्रे कथयति व्याख्याता, पाटलानीति तत्र मूले पश्यामः किमुक्तम्, उदाहरणमस्ति अग्रे। कथयति आदौ, बहुलग्रहणान्नेह पाटलानि पुष्पाणि। नाम वार्तिके बहुलग्रहणं कृतं खलु, बहुलस्य च अर्थं वयं जानीमः। क्वचित् प्रवृत्तिः क्वचिदप्रवृत्तिः, क्वचिद्विभाषा क्वचिदन्यदेव, एवं किल। तर्हि क्वचित् लुप् नापि भवति। कथयति अग्रे, बिल्वादित्वात् अण् इति। पाटलानि इत्यत्र तदेव, तत्र पाटलानि पुष्पाणि इति उदाहरणं खलु क्रियते। पाटलस्य पुष्पाणि इति विग्रहः तत्र उच्यते। तर्हि तत्र पाटल इति शब्दात् बिल्वादिभ्यो इत्यनेन सूत्रेण अणप्रत्ययः भवति। कुतः? बिल्वादिगणयं पाटलशब्दः पठितः इति कृत्वा। अतः पाटल अण आदिवृद्धिः, लकारोत्तरवर्तिनः अकारस्य लोपः, पाटला इति रूपं सिद्धं भवति। पाटल पाटला इति। अस्मात् अणो लुक् न भवति। कुतः? प्रकृते बहुलग्रहणसामर्थ्यात्। क्वचित् अप्रवृत्तिः इति बहुलस्य अर्थाश्रयणाच्च, एवं खलु। अतः बिल्वादित्वात् अण अत्र भवति इति भावः। अग्रे उच्यते, एवं साल्वानि, मूले पश्यन्तु, साल्वानि मूलानि, एवं किल। तर्हि तत्रापि बहुलग्रहणसामर्थ्यात् साल्वानि मूलानि इत्यत्रापि तत्र अनुदात्तादेश्च इत्यनेन सूत्रेण ऐं विधीयते, एवं खलु। अतः तस्य अयः लुक् न भवति, लुप् न भवति। लुप् न भवति यदि, तर्हि लुपियुक्तवद्व्यक्तिवचने इति अपि तत्र न प्रवर्तते। अतः विशेष्यानुसारं लिङ्गं भवति, साल्वानि मूलानि इति, एवं किल। अग्रे इदानीं मूले या पङ्क्तिः उक्ता वर्तते तस्याः अवतरणिकारूपेण ईषत् कथयन्नस्ति व्याख्याता। किं कथयति चेत् पश्यन्तु, ननु अशोकस्य पुष्पम् अशोकं, करवीरस्य पुष्पं करवीरम् इत्यत्रापि पुष्पमूलेषु बहुलमिति रूपी युक्तवद्वात् पुंस्ते अशोकः पुष्पं करवीरः पुष्पम् इति स्यात्, एवं खलु। अशोकस्य अशोकशब्दस्तु पुल्लिङ्गे, करवीरस्य करवीरशब्दस्तु पुल्लिङ्गे। तर्हि अशोकस्य पुष्पम् अशोकं, करवीरस्य पुष्पं करवीरम् इति यद् रूपं साध्यमानमस्ति अस्माभिः, विशेष्यलिङ्गानुसारं निष्पन्नयोः अशोकं करवीरम् इत्यनयोः अपि नपुंसकत्वं पुरस्कृत्य तत्रैव कथयन्नस्ति। इत्यत्रापि पुष्पमूलेषु बहुलम् इति लुपि, नाम लुपि सति युक्तवत्वात् पुंस्त्वे, नाम लुपि युक्तवद्व्यक्तिवचने इति यदि स्यात्, तर्हि अशोकशब्दस्य यल्लिङ्गं तदेव निष्पन्नस्य रूपस्य स्यात्। करवीर इति शब्दस्य यल्लिङ्गं तदेव निष्पन्नस्य रूपस्य लिङ्गमपि स्यात्। अतः एव कथयति, युक्तवत्वात् पुंस्त्वे अशोकः पुष्पं करवीरः पुष्पम् इति स्यात्, नाम एवं रीत्या उदाहरणं प्रयोक्तव्यं स्यात्। अतः कथयति, बहुलग्रहणात् क्वचित् लुगिति, मूले बहुलग्रहणात् इति मूले नोक्तं, मूले उक्तं बाहुलकात् क्वचित् लुक् इति। नाम तदेव बहुलग्रहणसामर्थ्यादेव क्वचित् तत्र लुक् अपि भवति। वस्तुतः एतेन किं विधीयमानम् अस्ति? लुप् विधीयमानं वर्तते। क्वचित् लुग् अपि भवति, वा न वा? उक्तं खलु, क्वचिदन्यदेव, क्वचित् अन्यद्विधानमेव भवति इति। अतः क्वचित् लुक् यदि अस्ति तर्हि तु लुपि युक्तवद्व्यक्तिवचने इति न भविष्यति, युक्तवद्भावो न भविष्यति। कुतः? यतः तत्र लुप् न लुक् कृतः वर्तते बहुलग्रहणसामर्थ्यात्। अतः तत्र युक्तवद्भावाभावे
विशेष्यस्य लिङ्गं तदेव अशोकं करवीरम् इत्यनयोः अपि लिङ्गं भविष्यति इत्यर्थः। एवं खलु। अग्रे कथयन्नस्ति, पश्यन्तु। तथा च युक्तवत्वस्या प्रवृत्तेः, अत्र पुस्तके किञ्चित् दोषः जातः अस्ति, एतदेव चिन्तयन् आसं किञ्चित्, नाम युक्तवत्वस्य प्रवृत्तेः इति उक्त इति पाठः अस्ति मम सविधे, मोतिलाल् बनारसिदास् इति पुस्तकस्य। भवन्तः प्रकाशनं यदि पश्यन्ति मोतिलाल् बनारसिदास्, तर्हि तत्र युक्तवत्वस्य प्रवृत्तेः इति जातमस्ति। तत्र एवं कुर्वन्तु, युक्तवत्वस्या प्रवृत्तेः अर्थात् युक्तवत्वस्य अप्रवृत्तेः इति कथयन्तु। लुक् जातः तर्हि लुपियुक्तवद्व्यक्तिवचने इति न भविष्यति खलु, अर्थात् युक्तवद्भावो न भविष्यति खलु इत्यर्थः। अतः प्रकृतेः लिङ्गवचनमपि अस्य निष्पन्नस्य रूपस्य विशेषणभूतस्य न भविष्यति इत्यर्थः। एवं खलु, तदेव। तथा च युक्तवत्वस्य अप्रवृत्तेः विशेष्यनिघ्नत्वम् एव इति भावः, नाम विशेष्यस्य यल्लिङ्गं यद्वचनं तदेव अत्र निष्पन्नस्य रूपस्यापि भविष्यति इति भावः, नाम इत्यर्थः। समीचीनम्। इति एतावान् विशेषः प्रकृते अस्मिन् पुष्पमूलेषु बहुलम् इति वार्तिके वर्तते। बहुलग्रहणसामर्थ्यात् तर्हि पश्यन्तु, अत्र अस्माभिः कियन्ति कार्याणि, कतिच प्रयोगाः अत्र साधिताः वर्तन्ते। समीचीनम्। अग्रे इदानीं वयं सूत्रं पठन्तः स्मः। प्रकरणस्यास्य उपान्तिमं सूत्रम्, अन्तिमं न उपान्तिमं सूत्रं वर्तते एवं। कथं? हरीतक्यादिभ्यश्च इति। तत्र हरीतक्यादिभ्यः इति एकं पदं वर्तते, पञ्चमी विभक्तेः बहुवचनान्तं पदं वर्तते। च इति अव्ययपदं वर्तते। तत्र अस्य विग्रहः इत्थं भवति। हरीतकी आदिः येषां ते हरीतक्यादयः, तेभ्यः हरीतक्यादिभ्यः बहुव्रीहिसमासो भवति। च इति अव्ययपदं भवति। लुप् च इत्यस्मात् लुप् इत्यनुवर्तते, फले लुक् इत्यस्मात् फले इत्यनुवर्तते। तस्य विकारः तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च समर्थानां प्रथमाद्वा इति एते च अधिकाराः अत्र लभ्यन्ते। सम्यक्। तत्र सूत्रस्य अर्थः कर्तव्यः, परन्तु तत्र कश्चन विषयः अस्ति, पश्यन्तु। हरीतक्यादीनामिति, अस्तु, तद् अन्यत् भिन्नः विषयः। आदौ अर्थं पश्यामः सूत्रस्य। मूले पश्यन्तु, एभ्यः फलप्रत्ययस्य लुप् स्यात् इत्युच्यते। एभ्यः नाम केभ्यः? हरितक्यादिगणे पठितेभ्यः शब्देभ्यः यः फलप्रत्ययः, विकारावयवपरकफलप्रत्ययः यः वर्तते, तस्य प्रत्ययस्य लुप् अर्थात् अदर्शनं भवति इत्यर्थः। सम्यक्। तर्हि तत्र गणः पठ्यते, हरीतक्यादिगणः पठ्यते। कथं? नाम तत्र के शब्दाः वर्तन्ते, नाम अत्र ग्रन्थे तु न पठितः सः गणः, गणपाठात् मया पठ्यते। शृण्वन्तु।
हरीतकी, कोशातकी, नखरञ्जनी, शष्कण्डी, दाडी, दोडी, श्वेतपाकी, अर्जुनपाकी, द्राक्षा, काला, ध्वाक्षा, गभीका, कंटकारिका, पिप्पली, चिंपा, चिंचा, शेफालिका। तर्हि एतावन्तः शब्दाः अस्मिन् गणे पठिताः वर्तन्ते। एभ्यः फलप्रत्यय से लुप् भवति। लुपः उद्देश्यं लुपि युक्तवद् व्यक्तिवचने अर्थात् युक्तवद् भाव एव। सम्यक् लोपः अपि प्रयोजनं, परन्तु मुख्यतया लुपि तत्र युक्तवद्भावोऽपि कर्तव्यः इत्यपि उद्देश्यं भवत्येव इति वयं जानीमः। सम्यक्। अग्रे उच्यते हरितक्यादीनामिति। मूले मूले पश्यन्तु सूत्रार्थानन्तरं हरितक्यादीनां लिङ्गमेव प्रकृतिवत्। एवं खलु तत्र व्याख्याता कथयति, नाम वार्तिकमिदं नाम इदं वार्तिकं भवति भोः। कथयति येषां प्रकृतिलिङ्गमेव लुप् प्रत्ययार्थे अतिदिश्यते न तु प्रकृतिवचनमपि इत्यर्थः। नाम हरितक्यादिगणे ये शब्दाः पठिताः वर्तन्ते तेषां प्रकृतिलिङ्गमेव नाम या प्रकृतिः भवति तस्याः यल्लिङ्गं तल्लिङ्गमेव लुप्तप्रत्ययार्थे नाम लुप्तप्रत्ययार्थः यः निष्पन्नः भवति तत्र प्रयोगः अथवा यद्रूपं तस्मिन् अतिदिश्यते न तु प्रकृतिवचनमपि इत्यर्थः। नाम प्रकृतेः यद्वचनम् अर्थात् संख्या या भवति तत्तु नातिदिश्यते इति किञ्चन वार्तिकं। वार्तिकस्य संख्या तु मूलेनोक्ता, परन्तु भाष्ये इदं वार्तिकवचनम् एतेन अत्र पङ्क्तिवत् अथवा सामान्यपङ्क्तिवत् पठितं ग्रन्थकारेण इत्यर्थः। एवं खलु। तर्हि तदेव नाम इतः पूर्वं तु अस्माभिः किं क्रियते स्म, तत्र लुपि सति युक्तवद् व्यक्तिवचने भवतः स्म। एवं खलु। नाम यथा युक्तस्य अर्थात् प्रकृतेः यथा लिङ्गं वचनं च भवति स्म तद्वदेव तत्र लुप्तप्रत्ययार्थे तयोरेव अतिदेशः अपि भवति स्म। अधुना तथा नास्ति। अधुना अत्र केवलं लिङ्गमेव तत्र अतिदेष्टव्यं वर्तते, वचनं तु न अतिदेष्टव्यं वर्तते इति श्रुतम् उदाहरणे अस्य इतोपि अस्माकं स्पष्टता तत्र भविष्यति। एवं खलु। तर्हि तत्र उदाह्रियते, मूले पश्यन्तु व्याख्याता तत्र इङ्गितं कुर्वन् अस्ति हरितक्य इति। मूले पश्यन्तु तत्र उच्यते हरितक्याः फलानि हरितक्यः इति। एवं खलु। तर्हि हरितक्याः फलानि हरितक्यः इत्येव उच्यते। तर्हि पश्यन्तु तत्र हरितक्याः फलानि इत्यस्मिन् अर्थे तत्र अवयवे च प्राण्यौषधिवृक्षेभ्यः इत्यनेन सूत्रेण अणप्रत्ययो भवति। तस्य अणः तत्र हरितक्यादिभ्यश्च इत्यनेन सूत्रेण लुप् भवति। सम्यक्। हरितकी इत्यत्र यल्लिङ्गं वर्तते तल्लिङ्गमेव अत्र हरितकी इति शब्दे अपि अतिदिश्यते। सम्यक्। वचनं तु न, तत्र बहुवचनम् अस्ति, परन्तु सद्य अत्रापि बहुवचनत्वमेव प्रयुक्तं वर्तते, परन्तु विग्रहे फलानि इति खलु उक्तं। फलानि बहूनि सन्ति, अतः बहुत्वं प्रयुक्तम्। एवं खलु। हरितकीनां फलानि इति
यदि कथ्यते स्म तर्हि कथं रूपं स्यात् तत्तु चिन्तनीयं, परन्तु सद्यः अत्रैव विमर्शं कुर्मः। आम्, अस्तु। अस्य उदाहरणस्य चर्चाम् अग्रिमे पाठे करिष्यामः। जातिङीषन्तः इत्यादि यद् व्याख्यात्र उच्यमानं वर्तते ततः अग्रे समन्वयनं करिष्यामः। एतावांश्च विषयः यः अत्र पठितः अस्माभिः तच्च बुद्धौ स्थापयामः। भवतु, अत्रैव मङ्गलम्। मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च तद्धितेषु प्राग्दीव्यतीयप्रकरणस्यास्य अस्माकं क्रमे तत्र पञ्चमः पाठः एषः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।